भारतो मम देशोऽयं भारतीयाश्च बान्धवाः परानुरक्तिरस्मिन् मे देशेऽस्ति मम सर्वदा समृद्धा विविधाश्चास्य या देशस्य परम्पराः सन्तीताः प्रतिमे नित्यम् अभिमानो नितं शिरः। नमो नमः सर्वेभ्यः। प्रातःकालस्य सर्वेभ्यः मनोरमाः शुभाशयाः। अहं शुभमः गणतन्त्रदिवसे संस्कृतभाषणं कुर्वन्नस्मि। अस्माकं देशः 749 वर्षे अगस्त मासस्य 15 दिनाङ्के स्वतन्त्रः अभवत्। परन्तु तदानीम् एतादृशं संविधानं नाम किमपि नास्ति। अतः डॉक्टर राजेन्द्र प्रसाद महोदयानाम् अध्यक्षतायां संविधाननिर्माणस्य एकस्याः परिषदः स्थापना जाता। यदा संविधाननिर्माणकार्यं समाप्तम् अभवत् तदा संविधानम् अङ्गीकृत्य देशे 059 वर्षे जनवरी मासस्य 26 दिनाङ्के अस्माकं देशः प्रजाप्रभुत्वराष्ट्रम् इति घोषितवन्तः। अस्मिन् निर्माणकार्ये डॉक्टर बाबासाहेब आम्बेडकर महोदयैः भूरि यत्नः कृतः। उत्तरं यत् समुद्रस्यैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र सन्ततिः। जयतु संस्कृतं, जयतु हिन्दुराष्ट्रम्। धन्यवाद।